ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 24 श्लोका 2। विधातारं घोरं स खलु तपसित्वा नचिरतः विधातारं घोरं स खलु तपसित्वा नचिरतः विधातारं घोरं स खलु तपसित्वा नचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैः अनिधनं पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं विधातारं घोरं स खलु तपसित्वा नचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं विधातारं घोरं स खलु तपसित्वा नचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तः जगत् इह जगदिह भवन्नायकम् इदं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्धन् इन्द्रात् अहरत दिवं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् विधातारं घोरं स खलु तपसित्वा नचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् विधातारं घोरं स खलु तपसित्वा नचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् विधातारं घोरं स खलु तपसित्वा नचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् विधातारं घोरं स खलु तपसित्वा नचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन्